सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं 4வது स्कन्दम् अथ 20ोऽध्यायः। मैत्रेय उवाच भगवान् अपि वैकुण्ठः साकं भगवता विभुः यज्ञैर्यज्ञपतिस्तुष्टो यज्ञभुक्तम् अभाषत। श्री भगवानुवाच येष ते कार्षीद्भङ्गम् अयमेदशतस्यः क्षमापयतात्मानम् अमुष्य क्षन्तुम् अर्हसि तुदीयस्तादवो लोके नरदेव नरोत्तमाः नाभिद्रुह्यन्ति भूतेभ्यो यर्हि नात्मा कळेवरम् पुरुषा यदि मुह्यन्ति स्वादृशा देवमायया श्रम एव परं जातो दीर्घया वृद्धसेवया अतः कायम् इमं विद्वान् अविद्या कामकर्मभिः आरब्ध इति नैवास्मिन् प्रतिबुद्धोऽनुषज्यते असंसक्तः शरीरेऽस्मिन् अमुनोत्पादिते गृहे अपत्ये द्रविणे वापि कः कुर्यान् ममताम्बुदः एकः शुद्धः स्वयं ज्योतिः निर्गुणोऽसौ गुणाश्रयः सर्वगुणावृतः साक्षी निरात्मात्मात्मनः परः य एवं सन्तमात्मानम् आत्मस्थं वेद पुरुषः नाज्यते प्रकृतिस्थोऽपि तद्गुणैः समयि स्थितः यस्वधर्मेण मां नित्यं निराशी श्रद्धयान्वितः भजते शनकैस्तस्य मनोराजन् प्रसीदति परित्यक्तगुणसंयग् दर्शनो विशदाशयः शान्तिं मे समवस्थानं ब्रह्म कैवल्यमश्नुते उदासीनं इवाध्यक्षं द्रव्यज्ञानक्रियात्मनां कूटस्थं इममात्मानं यो वेदाप्नोति शोभनं भिन्नस्य लिङ्गस्य गुणप्रवाहो द्रव्यक्रियाकारकचेतनात्मनः दृष्टासु सम्पत्सु विपत्सु सूरयो न विक्रियन्ते मयि बद्धसौहृदाः तमस्तमानो उत्तममध्यमादमः सुखे च दुःखे च जितेन्द्रियाशयः मयोपक्लृप्ता किल लोकसंयुतो विदत्स्ववीरा किल लोकरक्षणम् श्रेयः प्रजापालनम् एव राज्ञो यत्साम्पराये सुकृतात् षष्ठमंशम् हर्तान्यथा हृतपुण्यः प्रजानाम् अरक्षिता करहारोगमति एवं द्विजाग्र्यानुमतानुवृत्त धर्मप्रधानोऽन्यतमो वितास्याः ह्रस्वेन कालेन गृहोपयातान् द्रष्टासि सिद्धान् अनुरक्तलोकः वरं च मत्कञ्चन मानवेन्द्र वृणीष्वतेऽहं गुणशीलयन्त्रितः नाहम् अकैर्वै सुलभस्तपोभिः योगेन वा यत्समचित्तवर्ती। मैत्रेयोवाच स इत्थं लोकगुरुणा विश्वक्सेनेन विश्वजिते अनुशासितादेशं शिरसा जगृहे हरेः पृशन्तं पादयोः प्रेम्णा व्रीडितं स्वेन कर्मणा शतक्रतुं परिष्वज्य विद्वेषं विससर्जः भगवानत विश्वात्मा पृथुनोपहृतार्हणः समुज्जिहानया भक्त्या गृहीत चरणाम्बुजः प्रस्थानाभिमुखोऽप्येनम् अनुग्रह विलम्बितः पश्यन् पद्मपलाशाक्षो न प्रतस्ते सुहृत्सताम् साधिराजो रचिताञ्जलिर्हरिं विलोकितुं नाशकधश्रुलोचनः न किञ्चनोवाच स बाष्पविक्लवो हृदोपगुह्यामुमधाधावस्थितः
अथावमृज्याश्रुकला विलोकयन् अतृप्तदृक्कोच्चरमाह पूरुषम् पधा स्पृशन्तं क्षितिमं स उन्नति विन्यस्तहस्ताघ्रमुरङ्गविद्विषः पृथुर्वाच पृथुस्तुति आरम्भम् पृथुर्वाच वरान् विभोद्वद्वरदेश्वराद्भुतः कथं वृणीते गुणविक्रियात्मनां येनारघानामपि सन्ति देहिनां तान्येष कैवल्यपते वृणेन च न कामयेनाथ तदभ्यहं क्वचिद् न यत्र युष्मच्चरणाम्बुजासवः महत्तमान्तर्हृदयान्मुखच्युतो विदत्स्वकर्णायुतं येष मे वरः स उत्तमश्लोकमगन्मुखच्युतो भवत्पदाम्बोजसुधाखनानिलः स्मृतिं पुनर्विस्मृततत्त्ववर्त्मनां कुयोगिनां नो वितरत्यलम्बरैः यशः शिवं शुश्रवार्यसङ्गमे यदृच्छया चोपशृणोति ते सकृत् कथं गुणज्ञो विरमेद्विना पशुं श्रीर्यत्प्रवव्रे गुणसङ्ग्रहेच्छया अथा भजेत्वा किल पुरुषोत्तमं गुणालयं पद्मकरेवलालसः अप्यावयोर्येकपतिस्पृधोः कलिः न स्यात् कृतत्वच्चरणैकतानयोः जगज्जनन्यां जगदीश वैशसं स्यादेव यत्कर्मणि न समीहितं करोषि पल्भव्युरुधीनवत्सलः स्वयेव दिष्ण्येभिरतस्य किं तया भजन्त्यतत्त्वामत एव साधवो व्युधस्तमाया गुणविभ्रमोदयं भवत्पदानुस्मरणादृते सतां निमित्तमन्यद्भगवन्न विद्महे मन्ये गिरं ते जगतां विमोहिनीं वरं वृणीष्वेति भजन्तमात्तयत् वाचानुतन्त्या यदि ते जनोसितः कथं पुनः कर्म करोति मोहितः त्वन्माययाद्धा जनयीश खण्डितो यदन्यथा शास्त्ररुतात्मनो बुधः यथा चरेद् बालहितं पिता स्वयं तथा त्वमेवार्हसि न समीहितुं मैत्रेयुवाच इत्यादिराज्येन नुतस्त विश्वदृक् तमाह राजन्मयि भक्तिरस्तु ते दिष्ट्येदृशीतिर्मयि ते कृतायया मायां मदीयां तरति स्म दुस्त्यजां तत्त्वं कुरु मयादिष्टम् अप्रमत्तः प्रजापते मदादेशकरो लोकः सर्वत्राप्नोति शोभनम् मैत्रेय उवाच इति वैन्यस्य राजर्षेः प्रतिनन्द्यार्तवद्वचः पूजितो अनुगृहीत्वैनं गन्तुं चक्रेच्युतो मतिं देवर्षि पितृगन्धर्व सिद्धचारणपन्नघाः किन्नराप्सरसो मर्त्याः खगा भूतान्यनेकशः यज्ञेश्वरदिया राज्ञा वाग्विद्धाञ्जलिभक्तितः सभाजिताययुः सर्वे वैकुण्ठानुगतास्ततः भगवानपि राजर्षेः सोपाध्यायस्य चाच्युतः हरन्निव मनोमुष्य स्वधाम प्रत्यपद्यत अदृष्टाय नमस्कृत्य नृपः सन्दर्शितात्मने अव्यक्ताय च देवानां देवाय स्वपुरं ययौ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 20ोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।